यज्ञमवान्तरमवान्तरं यज्ञं भेजाते भेजाते यज्ञमवान्तरमवान्तरं यज्ञं भेजाते यज्ञं भेजाते भेजाते यज्ञं भेजाते इति भेजाते यज्ञं भेजाते इति भेजाते इति भेजाते भेजाते इति यायेति भेजाते भेजाते इति भेजाते इति भेजाते यायेति या प्रथमा प्रथमा येति या प्रथमा प्रथमा या प्रथमा व्यष्टका प्रथमा या प्रथमा व्यष्टका प्रथमा व्यष्टका तस्यां व्यष्टका प्रथमा व्यष्टका तस्यां व्यष्टका तस्यामुत्सृज्यं तस्यां व्यष्टका तस्यामुत्सृज्यं तस्यामुत्सृज्यमित्युत्सृज्यं याहुराहुरितीत्याहुरेश एष आहुरितीत्याहुरेश एष आहुराहुरेश वै वा एष आहुराहुरेश वै एष वै वा एष वै मासो वा एष वै मासः मासो वै मासो विशरो मासो वै मासो विशरः विशरो मासो विशर इति विशरो मासो विशर इति विशरो विशर इति पर्याप्लावे पुनः पर्याप्लावे मध्ये पर्याप्लावे पुनः पर्याप्लावे मध्ये पर्याप्लावे मध्ये षडहस्य मध्ये पर्याप्लावे मध्ये षडहस्य इति परि आप्लावे षडहस्य मध्ये षडहस्य सम्पद्येत षडहस्य मध्ये षडहस्य सम्पद्येत षडहस्य सम्पद्येत षडहैः सम्पद्येत षडहस्य सम्पद्येत षडहैः सम्पद्येत षडहैर्मासान् षडहैः सम्पद्येत षडहैर्मासान् सम्पद्येतेति मासान् षडहैर्मासान् सम्पाद्य मासान् षडहैर्मासान् सम्पाद्य सम्पाद्य मासान् सम्पाद्य यद्यत् सम्पाद्य मासान् सम्पाद्य यद्यत् सम्पाद्य यत् सप्तमगो सप्तमयत् सम्पाद्य यत् सप्तमयत् सम्पाद्य सप्तमगो सप्तमयद्यत् सप्तमहरः सप्तमयद्यत् सप्तमहरः सप्तमगो सप्तमहस्तस्मिन्नः सप्तमगो निर्वपेयर्वपेयर्निरष्टाकपालमष्टाकपालम्
अष्टाकपालं निर्वपेयो अष्टाकपालमित्यष्टाकपालं निर्वपेजुर्निर्वपेजुरैन्द्रमैन्द्रं वपेजुर्निर्निर्वपेजुरैन्द्रं वैन्द्रमैन्द्रं वपेजुर्वपेजुरैन्द्रं दधिदध्यैन्द्रं वपेजुर्वपेजुरैन्द्रं दधीन्द्रं दधिदध्यैन्द्रमैन्द्रं दधीन्द्रायेन्द्राय दध्यैन्द्रमैन्द्रं दधीन्द्राय इन्द्रायेन्द्राय दधिदधीन्द्राय मरुत्वते मरुत्वतेन्द्राय दधिदधीन्द्राय मरुत्वते मरुत्वते मरुत्वत इन्द्रायेन्द्राय मरुत्वते पुरोडाशं पुरोडाशं मरुत्वत इन्द्रायेन्द्राय मरुत्वते पुरोडाशं मरुत्वते पुरोडाशं पुरोडाशं मरुत्वते मरुत्वते पुरोडाशमेकादशकपालमेकादशकपालं पुरोडाशं मरुत्वते मरुत्वते पुरोडाशमेकादशकपालं पुरोडाशमेकादशकपालमेकादशकपालं पुरोडाशं पुरोडाशमेकादशकपालं वैश्वदेवं वैश्वदेवमेकादशकपालं पुरोडाशं पुरोडाशमेकादशकपालं वैश्वदेवं एकादशकपालं वैश्वदेवं वैश्वदेवमेकादशकपालमेकादशकपालं वैश्वदेवं द्वादशकपालं द्वादशकपालं वैश्वदेवमेकादशकपालमेकादशकपालं वैश्वदेवं द्वादशकपालं एकादशकपालमित्येकादशकपालं वैश्वदेवं द्वादशकपालं द्वादशकपालं वैश्वदेवं वैश्वदेवं द्वादशकपालमग्नेरग्नेर्द्वादशकपालं वैश्वदेवं वैश्वदेवं द्वादशकपालमग्नेरग्नेमिति वैश्वादेवं द्वादशकपालमग्नेरग्नेर्द्वादशकपालं द्वादशकपालमग्नेर्वैवाग्नेर्द्वादशकपालं द्वादशकपालमिति द्वादशकपालम् अग्नेर्वैवा अग्नेरग्नेर्वै वसुमतो वसुमतो वा अग्नेरग्नेर्वै वसुमतः वसुमतो वै वै वसुमतः प्रातस्सवनं प्रातस्सवनं वसुमतो वै वै वसुमतः प्रातस्सवनं वसुमतः प्रातस्सवनं प्रातस्सवनं वसुमतो वसुमतः प्रातस्सवनं यद्यत् प्रातस्सवनं वसुमतो वसुमतः प्रातस्सवनं यद्यत् वसुमतः यद्यत् प्रातस्सवनं प्रातस्सवनं यदग्नये अग्नये यत् प्रातस्सवनं प्रातस्सवनं यदग्नये सवनमिति प्रातः सवनं यदग्नये अग्नये यद्यदग्नये वसुमते वसुमते अग्नये यद्यदग्नये वसुमते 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 अग्नये अग्नये वसुमते पुरोडाशं पुरोडाशं वसुमते अग्नये अग्नये वसुमते पुरोडाशं वसुमते पुरोडाशं पुरोडाशं वसुमते वसुमते पुरोडाशं अष्टाकपालं पुरोडाशं वसुमते वसुमते पुरोडाशं अष्टाकपालं वसुमते पुरोडाशं अष्टाकपालं पुरोडाशं अष्टाकपालं निर्भवन्ति अष्टाकपालं पुरोडाशं अष्टाकपालं निर्भवन्ति अष्टाकपालं निर्वपन्ति देवतान् निर्वपन्ति देवतान् निर्वपन्ति देवतामेवैव देवतान् निर्वपन्ति देवतामेव देवतामेव तत्तदेव देवतामेव तत्तदेवैव तद्भागिनीं तदेवैव तद्भागिनीं तत्तद्भागिनीं कुर्वन्ति भागिनीं तत्तद्भागिनीं कुर्वन्ति भागिनीं कुर्वन्ति समनं कुर्वन्ति भागिनीं कुर्वन्ति सवनं कुर्वन्ति सवनमष्टाभिरष्टाभिः सवनं कुर्वन्ति सवनमष्टाभिरष्टाभिः समनमष्टाभिरुपोपाष्टाभिः समनमष्टाभिरुपोपाष्टाभिरष्टाभिरुपयन्ति यन्त्युपाष्टाभिरष्टाभिरुपयन्ति यन्त्युपोपयन्ति यद्यद्यन्त्युपोपयन्ति यत् यद्यद्यन्त्यैन्द्रमैन्द्रं दधिदध्यैन्द्रं दधि भवति दध्यैन्द्रमैन्द्रं दधि भवति दधि भवतीन्द्रमिन्द्रं भवति दधि भवतीन्द्रं भवतीन्द्रमेवैवेन्द्रं भवति भवतीन्द्रमेव इन्द्रमेवैवेन्द्रमिन्द्रमेव तत्तदेवेन्द्रमिन्द्रमेव तदेवैव तद्भागधेयात्तदेवैव तद्भागधेयान्नभागधेयान्नभागधेयान्नश्यावयन्ति च्यावयन्ति भागधेयादिति च्यावयन्तीन्द्रस्य च्यावयन्ति च्यावयन्तीन्द्रस्य वैवा इन्द्रस्य
च्यावयन्तीन्द्रस्य वै वै वा इन्द्रस्येन्द्रस्य वै मरुत्वतो मरुत्वतो वा इन्द्रस्येन्द्रस्य वै मरुत्वतः मरुत्वतो मरुत्वतो वै वै मरुत्वतो माध्यन्दिनं माध्यन्दिनं मरुत्वतो वै वै मरुत्वतो माध्यन्दिनं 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 मरुत्वतो मरुत्वतो माध्यन्दिनकोसवनकोसवनं माध्यन्दिनं मरुत्वतो मरुत्वतो माध्यन्दिनकोसवनं माध्यन्दिनकोसवनं माध्यन्दिनं माध्यन्दिनकोसवनं यज्जत्सवनं माध्यन्दिनं माध्यन्दिनकोसवनं यज्जत्सवनकोसवनं यदिन्द्रायेन्द्राय यत्सवनकोसवनं यदिन्द्राय राजेन्द्राय यज्जनिन्द्राय मरुत्वते मरुत्वत इन्द्राय यज्जनिन्द्राय मरुत्वते मरुत्वत इन्द्रायेन्द्राय मरुत्वते पुरोडाशं पुरोडाशं मरुत्वत इन्द्रायेन्द्राय मरुत्वते पुरोडाशं मरुत्वते पुरोडाशं पुरोडाशं मरुत्वते मरुत्वते पुरोडाशमेकादशकपालमेकादशकपालं पुरोडाशं मरुत्वते मरुत्वते पुरोडाशमेकादशकपालमेकादशकपालं पुरोडाशं पुरोडाशमेकादशकपालं निर्भवन्ति निर्भवन्त्येकादशकपालं पुरोडाशं पुरोडाशमेकादशकपालं निर्भवन्ति एकादशकपालं निर्भवन्ति निर्भवन्त्येकादशकपालमेकादशकपालं निर्भवन्ति देवतां देवतां निर्भवन्त्येकादशकपालमेकादशकपालं निर्भवन्ति देवतां निर्भवन्ति देवतां देवतां निर्भवन्ति निर्भवन्ति देवतामेवैव देवतां निर्भवन्ति निर्भवन्ति देवतामेव देवतामेवैव देवतां देवतामेव तत्तदेव देवतां देवतामेव तदेवैव तद्भागिनीं भागिनीन्द्रदेवैव तद्भागिनीं भागिनीं भागिनीं तत्तद्भागिनीं कुर्वन्ति कुर्वन्ति भागिनीं तत्तद्भागिनीं कुर्वन्ति भागिनीं कुर्वन्ति कुर्वन्ति भागिनीं भागिनीं कुर्वन्ति सवनं सवनं कुर्वन्ति भागिनीं भागिनीं कुर्वन्ति सवनं कुर्वन्ति सवनं कुर्वन्ति कुर्वन्ति सवनमेकादशभिरेकादशभिः सवनं कुर्वन्ति कुर्वन्ति सवनमेकादशभिः सवनमेकादशभिः सवनमेकादशभिरुपोपैकादशभिः सवनकोसवनमेकादशभिरुपादैकादशभिरेकादशभिरुपयन्ति यन्त्युपैकादशभिरेकादशभिरुपयन्ति एकादशाभिरुपयन्ति यन्त्युपोपयन्ति विश्वेषां विश्वेषां यन्त्युपोपयन्ति विश्वेषां विश्वेषां यन्त्यन्ति विश्वेषां वै वै विश्वेषां यन्त्यन्ति विश्वेषां वै विश्वेषां वै वै विश्वेषां विश्वेषां वै देवानां देवानां वै विश्वेषां विश्वेषां वै देवानां देवानां वै वै देवानां भूमतां देवानां वै वै देवानां भूमतां देवानां देवानां भूमतां तृतीयसवनं भूमतां देवानां तृतीयसवनं तृतीयसवनं भूमतां तृतीयसवनं यज्जत्तृतीयसवनं भूमतां तृतीयसवनं यज्जत्तृतीयसवनं तृतीयसवनं यद्वैश्वदेवं वैश्वदेवं यत्तृतीयसवनं तृतीयसवनं यद्वैश्वदेवं वैश्वदेवं वैश्वदेवं यद्वैश्वदेवं द्वादशकपालं द्वादशकपालं वैश्वदेवं यद्वैश्वदेवं द्वादशकपालं वैश्वदेवं द्वादशकपालं द्वादशकपालं वैश्वदेवं वैश्वदेवं द्वादशकपालं निर्भवन्ति निर्भवन्ति द्वादशकपालं वैश्वदेवं द्वादशकपालं निर्भवन्ति विश्वदेवमिति वैश्वदेवं द्वादशकपालं निर्भवन्ति निर्भवन्ति द्वादशकपालं निर्भवन्ति द्वादशकपालं निर्भवन्ति द्वादशकपालमिति द्वादशकपालं निर्भवन्ति देवता देवता निर्भवन्ति निर्भवन्ति देवता एवैव देवता निर्भवन्ति निर्भवन्ति देवता एव देवता एवैव देवता देवता एव तत्तदेव देवता देवता एव तदेवैव तद्भागिनीर्भागिनीस्तदेवैव तद्भागिनीर्भागिनीस्तत्तद्भागिनीः कुर्वन्ति कुर्वन्ति भागिनीस्तत्तद्भागिनीः कुर्वन्ति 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 भागिनीर्भागिनीः कुर्वन्ति सवनकं सवनं कुर्वन्ति भागिनीर्भागिनीः कुर्वन्ति सवनं कुर्वन्ति सवनकं सवनं कुर्वन्ति कुर्वन्ति सवनं द्वादशभिः सवनं कुर्वन्ति कुर्वन्ति सवनं द्वादशभिः सवनकं सवनं द्वादशभिरुपद्वादशभिः सवनकं सवनं द्वादशभिरुपद्वादशभिरुपयन्ति यन्त्युपद्वादशभिः
ज्योतिर्जीवा ज्योतिः जीवा ज्योतिर्जीवाज्योतिरसीमह्यसीमहि ज्योतिर्जीवाज्योतिरसीमहि ज्योतिर्जीमह्यसीमहि ज्योतिर्जीमहीतीत्यसीमह्यसीमहि चमुतोमुत इत्यसीमह्यसीमहि चमुतः चमुत आयतामायताममुत इति चमुत आयतामायताममुतोमुत आयतागुंषक्षणायताममुतोमुत आयतागुंषट् आयतागुंषक्षणायतामायतागुंषन्मासो मासश्षणायतामायतागुंषन्मासः आयतामित्यायतामासो मासश्षक्षन्मासो ब्रह्मसामं मासश्षक्षन्मासो ब्रह्मसामं मासो ब्रह्मसामं भवति ब्रह्मसामं मासो ब्रह्मसामं भवति ब्रह्मसामं भवत्ययमयं भवति ब्रह्मसामं भवत्ययं साममिति ब्रह्मा सामयमयं भवति भवत्ययं वै वा अयं भवति भवत्ययं वै अयमयं वै लोको वा अयमयं वै लोकः लोको वै लोको ज्योतिर्लोको वै लोको ज्योतिः ज्योतिर्लोको ज्योतिः प्रजा ज्योतिर्लोको ज्योतिः प्रजा ज्योतिः प्रजा ज्योतिः प्रजा ज्योतिरिममिमं ज्योतिः प्रजा ज्योतिरिमं जयति प्राजा ज्योतिरिममेवैवेमं ज्योतिरिममेवैवेममिममेव तत्तदेवेममिममेव तदेव तल्लोकं तदेवैव तल्लोकं तत्तल्लोकं पश्यन्तः लोकं तत्तल्लोकं पश्यन्तः लोकं पश्यन्तो भिवदन्तः पश्यन्तो लोकं पश्यन्तो भिवदन्तः पश्यन्तः भिवदन्तः पश्यन्तो भिवदन्तः आयन्ति यन्ता भिवदन्तो आयन्ति इत्यभिवदन्तः आयन्ति देवानां वै देवानां